ईश्वर सहस्र नाम स्तोत्रम् अस्य श्री शनैश्चर सहस्र नाम स्तोत्र महामंत्रस्य काश्यपर्षिः अनुष्टुप् छन्दः शनैश्चरो देवता शं बीजं नं शक्तिः मं कीलकम् शनैश्चर प्रसाद सिद्ध्यर्थे जपे विनियोगः शनैश्चराय अंगुष्टाभ्यां नमः मंदगतये तर्जनीभ्यां नमः अधोक्षजाय मध्यमाभ्यां नमः सौरये अनामिकाभ्यां नमः शुष्कोदराय कनिष्ठिकाभ्यां नमः छायात्मजाय करतलकरपृष्ठाभ्यां नमः शनैश्चराय हृदयाय नमः मन्दगतये शिरसे स्वाहा अधोक्षजाय शिखायै वषट् सौरये कवचाय हुम् शुष्कोदराय नेत्रत्रयाय वौषट् छायात्मजाय अस्त्राय फट् भूर्भुवस्वरोम् इति दिग्बन्धः ध्यानम् चापासनो गृध्रधरस्तु नीलः प्रत्यङ्मुखः काश्यपगोत्रजातः सशूलचापेषु गदाधरो व्यात् सौराष्ट्रदेशप्रभवश्च शौरिः नीलाम्बरो नीलवपुः किरीटी गृध्रासनस्थो विकृताननश्च केयूरहारादिविभूषिताङ्गः सदास्तु मे मन्दगतिप्रसन्नः अमिताभाष्यगहरः अशेषदुरितापहः अघोररूपो अतिदीर्घकायो अशेषभयानकः अनन्तो अन्नदाता च अश्वत्थमूलजपे प्रियः अतिसम्पत्प्रदो अमोघः अन्यस्तुत्या प्रकोपितः अपराजितो अद्वितीयः अतितेजो अभयप्रदः अष्टमस्तो अञ्जननिभः अखिलात्मार्कनन्दनः अतिदारुण अक्षोभ्यः अप्सरोभिः प्रपूजितः अभीष्टफलदो अरिष्टमथनो अमरपूजितः अनुग्राह्यो अप्रमेय पराक्रमविभीषणः असाध्ययोगो अखिल दोषघ्नो अपराकृतः अप्रमेयो अतिसुखदः अमराधिपूजितः अवलोकात् सर्वनाशः अश्वत्थामद्विरायुधः अपराधसहिष्णुश्च अश्वत्थामसुपूजितः अनन्तपुण्यफलदो अतृप्तोऽतिबलोऽपि च अवलोकात् सर्ववन्द्यः अक्षीणकरुणानिधिः अविद्यामूलनाशश्च अक्षय्यफलदायकः आनन्दपरिपूर्णश्च आयुष्कारक एव च आश्रितेष्टार्थवरदः आधिव्याधिहरोऽपि च आनन्दमय आनन्दकरो आयुधधारकः आत्मचक्राधिकारी च आत्मस्तुत्य
नित्यपरायणः आयुष्करो अनुपूर्यः आतायत्त जगत्त्रयः आत्मनाम जपप्रीतः आत्माधिकफलप्रदः आदित्यसंभवो आर्तिभञ्जनो आत्मरक्षकः आपद्बान्धवानन्दरूपो आयुःप्रदोऽपि च आकर्णपूर्णचापश्च आत्मोद्दिष्टद्विजप्रदः आनुकूल्यो आत्मरूप प्रतिपादानसुप्रियः आत्मा रामो आदिदेव आपन्नार्तिविनाशनः इन्दिरार्चितपादश्च इन्द्रभोगफलप्रदः इन्द्रदेवस्वरूपश्च इष्टेष्टवरदायकः इष्टापूर्तिप्रदो इन्दुमतीष्टवरदायकः इन्दिरारमणप्रीतः इन्द्रवंशकृपार्चितः इहामुत्रेष्टफलदः इन्दिरारमणार्चितः ईद्रियो ईश्वरप्रीतः ईशनात्रयवर्जितः उमास्वरूप उद्बोध्यः उशना उत्सवप्रियः उमादेव्यर्चनप्रीतः उच्चस्थोच्चफलप्रदः पुरप्रकाशो उच्चस्थ योगदोरुपराक्रमः ऊर्ध्वलोकादि सञ्चारी ऊर्ध्वलोकादिनायकः ऊर्जस्वी ऊणपादश्च ऋकाराक्षरपूजितः ऋषिप्रोक्तपुराणज्ञः ऋषिभिः परिपूजितः ऋग्वेदवन्द्यो ऋग्रूपी ऋजुमार्गप्रवर्तकः दुलितोद्धारको लोतभवपाशप्रभञ्जनः लूकाररूपको लब्धधर्ममार्गप्रवर्तकः एकाधिपत्यसाम्राज्यप्रदो येनौघनाशनः एकपाद्येकोनविंशतिमासभुक्तिदः एकोनविंशतिवर्षदशो येनाङ्कपूजितः ऐश्वर्यफलदो ऐन्द्र ऐरावतसुपूजितः ओङ्कारजपसुप्रीत ओङ्कारपरिपूजितः ओङ्कारबीजो औदार्यहस्तो औन्नत्यदायकः औदार्यगुण औदार्यशीलो औषधकारकः करपङ्कजसन्नद्धधनुश्च करुणानिधिः कालः कठिनचित्तश्च कालमेघसमप्रभः किरीटी कर्मकर्कारयिता कालसहोदरः कालाम्बरः कालवाहः कर्मटः काश्यपान्वयः कालचक्रप्रभेदी च कालरूपी च कारणः कालमूर्तिः कालभर्ता किरीटमकुटोज्ज्वलः कार्यकारणकालज्ञः काञ्चनाभरथान्वितः कालदंश्रः क्रोधरूपः कराळी कृष्णकेतनः कालात्मा कालकर्ता च कृतान्तः कृष्णगोप्रियः कालाग्निरुद्ररूपश्च काश्यपात्मजसम्भवः कृष्णवर्णः यश्चैव कृष्णगोक्षीरसुप्रियः कृष्णगोघृतसुप्रीतः कृष्णगोधदिसुप्रियः कृष्णगावैकचित्तश्च कृष्णगोदानसुप्रियः कृष्णगोदत्तहृदयः कृष्णगोरक्षणप्रियः कृष्णगोगाग्रचित्तस्य सर्वपीडानिवारकः कृष्णगोदानशान्तस्य सर्वशान्तफलप्रदः कृष्णगोस्नानकामस्य गङ्गास्नानफलप्रदः
कृष्णगोरक्षणस्याशु सर्वाभीष्टफलप्रदः कृष्णगावप्रियश्चैव कपिला पशुषु प्रियः कपिला क्षीरपानस्य सोमपानफलप्रदः कपिला दानसुप्रीतः कपिलाद्यहुतप्रियः कृष्णश्च कृत्तिकान्तस्थ कृष्णगोवत्ससुप्रियः कृष्णमाल्याम्बरधरः कृष्णवन्दतनोरुहः कृष्णकेतुः कृशकृष्णदेहः कृष्णाम्बरप्रियः क्रूरचेष्टः क्रूरभावक्रूरदंशः कुरूपि च कमलापतिसंसेव्यः कमलोद्भवपूजितः कामितार्थप्रदः कामधेनुपूजनसुप्रियः कामधेनुसमाराध्यः कृपायुषविवर्धनः कामधेन्वैकचित्तश्च कृपराजसुपूजितः कामदोग्धा च क्रुद्धश्च गुरुवंशसुपूजितः कृष्णाङ्गमगिषीदोग्धा कृष्णेन कृतपूजनः कृष्णाङ्गमगिषीदानप्रियकोणस्त एव च कृष्णाङ्गमगिषीदानलोलुपः कामपूजितः क्रूरावलोकनात् सर्वनाशः कृष्णाङ्गदप्रियः खद्योदः खण्डनः खड्गधरः केचन पूजितः खरांशुतनयश्चैव खगानाम् पतिवाहनः गोसवासक्तहृदय गोचरस्थानदोषकृते गृहराश्याधिपश्चैव गृहराजमहाबलः गृध्रवाहो गृहपति गोचरो गानलोलुपः घोरो घर्मो घनतमो घर्मी घनकृपान्वितः घननीलाम्बरधरो मादिवर्णसुसंज्ञितः चक्रवर्ती समाराध्यश्चन्द्रमत्या समर्चितः चन्द्रमत्यार्तिहारी च चराचरसुखप्रदः चतुर्भुजश्चापहस्तश्चराचरहितप्रदः छायापुत्रश्चत्रधरश्चाया देवी सुतस्तथा जयप्रदो जगन्मीलो जपताम् सर्वसिद्धिदः जपविद्वस्तविमुखो जम्भारि परिपूजितः जम्भारिवन्द्यो जयदो जगज्जनमनोहरः जगत्त्रयप्रगुपितो जगत्राणपरायणः जयो जयप्रदश्चैव जगदानन्दकारकः ज्योतिश्च ज्योतिषाम् श्रेष्ठो ज्योतिश्शास्त्रप्रवर्तकः झर्झरीकृतदेहश्च झल्लरीवाद्यसुप्रियः ज्ञानमूर्तिर्ज्ञानगम्यो ज्ञानी ज्ञानमहानिधिः ज्ञानप्रबोधकश्चैव ज्ञानदृष्ट्यावलोकितः टङ्किताखिलोकश्च टङ्कितैनस्तमोरविः टङ्कारकारकश्चैव टिङ्कृतोटाम्भरप्रियः टकारमय सर्वस्वष्ठकारकृतपूजितः ढक्कावाद्यप्रीतिकरो डमड्डमरुकप्रियः डम्बरप्रभवो डम्बो ढक्कानादप्रियङ्करः दागिनी शाकिनी भूत सर्वोपद्रवकारकः दागिनी शाकिनी भूत सर्वोपद्रवनाशकः डकाररूपो डाम्भीको नकार जपसुप्रियः नकारमयमन्त्रार्थो नकारैकशिरोमणिः नकारवचनानन्दो नकारकरुणामयः नकारमय सर्वस्वो नकारैकपरायणः तर्जनी धृतमुद्रश्च तपसाम् फलदायकः त्रिविक्रमनुतश्चैव त्रयीमयवपुर्धरः तपस्वी तपसा दग्धदेहो ताम्राधरस्तथा त्रिकालवेदितव्यश्च त्रिकालमतितोषितः तुलोच्चजस्त्रासकरो तिलतैलप्रियस्तथा तिलान्नसन्तुष्टमनो तिलदानप्रियस्तथा
तिलभक्ष्य प्रियश्चैव तिलचूर्ण प्रियस्तथा तिलखंड प्रियश्चैव तिलापूप प्रियस्तथा तिलहोम प्रियश्चैव तापत्रय निवारकः तिलतर्पण संतुष्टो तिलतैलान्न दोषितः तिलैकदत्त हृदयो तेजस्वी तेजसान्निधिः तेजसा नित्य संकाशो तेजोमयमपुर्धरः तत्त्वज्ञस्तत्त्वगस्तीव्रस्तपो रूपस्तपोमयः तुष्टिदस्तुष्टिदृष्टीक्ष्णस्त्रिमूर्तिस्त्रिगुणात्मकः तिलदीपप्रियश्चैव तस्य पीडानिवारकः तिलोत्तमामेनकादिनर्तनप्रिय एव च त्रिभागमष्टवर्गश्च स्थूलरोमास्थिरस्तथा स्थितस्थायीस्थापकश्च स्थूलसूक्ष्मप्रदर्शकः दशरथार्चितपादश्च दशरथस्तोत्रदोषितः दशरथप्रार्थनाक्लृप्तदुर्भिक्षविनिवारकः दशरथप्रार्थनाक्लृप्तवरद्वयप्रदायकः दशरथस्वात्मदर्शी च दशरथाभीष्टदायकः दोर्भिर्धनुर्धरश्चैव दीर्घश्मश्रुजटाधरः दशरथस्तोत्रवरदो दशरथाभीप्सितप्रियः दशरथस्तोत्रसन्तुष्टो दशरथेन सुपूजितः द्वादशाष्टमजन्मस्तो देवपुङ्गवपूजितः देवदानवदर्पघ्नो दिनं प्रतिमुनिस्तुतः द्वादशस्थो द्वादशात्मा सुतो द्वादशनामभृत् द्वितीयस्थो द्वादशार्कसूनुर्दैवज्ञपूजितः दैवज्ञचित्तवासी च दमयन्त्या सुपूजितः द्वादशाब्दं तु दुर्भिक्षकारी दुष्वप्ननाशनः दुराराध्यो दुराधर्षो दमयन्ती वरप्रदः दुष्टदूरो दुराचारशमनो दोषवर्जितः दुःसहो दोषहन्ता च दुर्लभो दुर्गमस्तथा दुःखप्रदो दुःखहन्ता दीप्तरञ्जितदिङ्मुखः दीप्यमानमुखाम्बोजो दमयन्त्या शिवप्रदः दुर्निरीक्षो दृष्टमात्र दैत्यमण्डलनाशकः द्विजदानैकनिरतो द्विजाराधनतत्परः द्विजसर्वार्तिहारी च द्विजराजसमर्चितः द्विजदानैकचित्तश्च द्विजराजप्रियङ्करः द्विजो द्विजप्रियश्चैव द्विजराजेष्टदायकः द्विजरूपो द्विजश्रेष्ठो दोषदो दुःसहोऽपि च देवादिदेवो देवेशो देवराजसुपूजितः देवराजेष्टवरदो देवराजप्रियङ्करः देवादिवन्दितो दिव्यतनुर्देवशिखामणिः देवनागप्रियश्चैव देवदेशिकपुङ्गवः द्विजात्मजसमाराध्यो ध्येयो धर्मी धनुर्धरः धनुष्मान्धनदाता च धर्माधर्मविवर्जितः धर्मरूपो धनुर्दिव्यो धर्मशास्त्रात्मचेतनः धर्मराजप्रियकरो धर्मराजसुपूजितः धर्मराजेष्टवरदो धर्माभीष्टफलप्रदः नित्यतृप्तस्वभावश्च नित्यकर्मरतस्तथा निजपीडार्तिहारी च निजभक्तेष्टदायकः निर्मांसदेहो नीलश्च निजस्तोत्रबहुप्रियः नलस्तोत्रप्रियश्चैव नलराजसुपूजितः नक्षत्रमण्डलगतो नमतां प्रियकारकः नित्यार्चितपदाम्बोजो निज्ञाज्ञापरिपालकः नवग्रहवरो नीलवपुर्नलकरार्चितः नलप्रियानन्दितश्च नलक्षेत्रनिवासकः नलपाकप्रियश्चैव नलपद्मञ्जनक्षमः नलसर्वार्तिहारी च नलेनात्मार्थपूजितः निपाटवीनिवासश्च नलाभीष्टवरप्रदः
नलतीर्थ सगस्नान सर्वपीडा निवारकः नले ददर्शनस्याशु साम्राज्यपदवीप्रदः नक्षत्रराश्याधिपश्च नीलध्वजविराजितः नित्यगोगरतश्चैव नवरत्नविभूषितः नवधा भज्यते कश्च नवीकृतजगद्वयः नवग्रहाधिपश्चैव नवाक्षरजपप्रियः नवात्मा नवचक्रात्मा नवतत्त्वाधिपस्तथा नवोदनप्रियश्चैव नवधान्यप्रियस्तथा निष्कण्टको निःस्पृहश्च निरपेक्षो निरामयः नागराजार्चितपदो नागराजप्रियङ्करः नागराजेष्टवरदो नागाभरणभूषितः नागेन्द्रनागनिरतो नानाभरणभूषितः नवमित्रस्वरूपश्च नानाश्चर्यविधायकः नानाद्वीपाधिकर्ता च नानालिपिसमावृतः नानारूपजगत्स्रष्टा नानारूपजनाश्रयः नानालोकाधिपश्चैव नानाभाषाप्रियस्तथा नानारूपाधिकारी च नवरत्नप्रियस्तथा नानाविचित्रवेषाढ्यो नानाचित्रविधायकः नीलजीमोत सङ्काशो नीलमेघसमप्रभः नीलाञ्जनचयप्रख्यो नीलवस्त्रधरप्रियः नीचभाषाप्रचारज्ञो नीचे स्वल्पफलप्रदः नानागमविधानज्ञो नानानृपसमावृतः नानावर्णकृतिश्चैव नानावर्णस्वरार्तवः नागलोकान्तवासी च नक्षत्रत्रयसंयुतः नवाधिलोकसम्भूतो नामस्तोत्र बहुप्रियः नामपारायणप्रीतो नामार्चनवरप्रदः नामस्तोत्रैकचित्तश्च नानारोगार्तिभञ्जनः नवग्रहसमाराध्यो नवग्रहभयापहः नवग्रहसुसम्पूज्यो नानावेदसुरक्षकः नवग्रहाधिराजश्च नवग्रहजपप्रियः नवग्रहमयज्योतिर्नवग्रहवरप्रदः नवग्रहानामधिपो नवग्रहसुपीडितः नवग्रहाधीश्वरश्च नवमाणिक्यशोभितः परमात्मा परब्रह्म परमैश्वर्यकारणः प्रपन्नभयहारी च प्रमत्तासुरशिक्षकः प्राशहस्तः पङ्गुपादो प्रकाशात्मा प्रतापवान् पावनः परिशुद्धात्मा पुत्रपौत्रप्रवर्धनः प्रसन्नात् सर्वसुखदः प्रसन्ने क्षण एव च प्रजापत्यः प्रियकरः प्रणतेऽप्सितराज्यदः प्रजानां जीवहेतुश्च प्राणिनां परिपालकः प्राणरूपी प्राणधारी प्रजानां हितकारकः प्राज्ञः प्रशान्तः प्रज्ञावान् प्रजारक्षणदीक्षितः प्रावृषेण्यः प्राणकारी प्रसन्नोत्सववन्दितः प्रज्ञानिवासहेतुश्च पुरुषार्थैकसाधनः प्रजागरः प्रानुकूल्यः पिङ्गलाक्षः प्रसन्नधीः प्रपञ्चात्मा प्रसविता पुराणपुरुषोत्तमः पुराणपुरुषश्चैव पुरुहूतः प्रपञ्चधृत् प्रतिष्ठितः प्रीतिकरप्रियकारी प्रयोजनः प्रीतिमान् प्रवरस्तुत्यः पुरोरवसमर्जितः प्रपञ्चकारी पुण्यश्च पुरुहूतसमर्जितः पाण्डवादिषु संसेव्यः प्रणवः पुरुषार्थदः पयोदसमवर्णश्च पाण्डुपुत्रार्तिभञ्जनः पाण्डुपुत्रेष्टदाता च पाण्डवानां हितङ्करः
पञ्च पाण्डव पुत्राणां सर्वाभीष्टफलप्रदः पञ्च पाण्डव पुत्राणां सर्वानिष्टनिवारकः पाण्डुपुत्राद्यर्चितश्च पूर्वजश्च प्रपञ्चभृत् परचक्रप्रभेदी च पाण्डवेषु वनप्रदः परब्रह्मस्वरूपश्च पराज्ञा परिवर्जितः परात्परः पाशहन्ता परमानुः प्रपञ्चकृत् पातङ्गी पुरुषाकारः परशम्भुसमुद्भवः प्रसन्नात् सर्वसुखदः प्रपञ्चोद्भवसम्भवः प्रसन्नः परमोदारः पराहङ्कारभञ्जनः परः परमकारुण्यः परब्रह्ममयस्तथा प्रपन्नभयहारी च प्रणतार्तिहरस्तथा प्रसादकृत्प्रपञ्चश्च पराशक्तिसमुद्भवः प्रदानपावनैश्चैव प्रशान्तात्मा प्रभाकरः प्रपञ्चात्मा प्रपञ्चोपशमनः पृथिवीपतिः परशुरामसमाराध्यः परशुरामपरप्रदः परशुरामचिरञ्जीविप्रदः परसमावनः परमहंसस्वरूपश्च परमहंससुपूजितः पञ्चनक्षत्राधिपश्च पञ्चनक्षत्रसेवितः प्रपञ्चरक्षितश्चैव प्रपञ्चस्य भयङ्करः फलदानप्रियश्चैव फलहस्तः फलप्रदः फलाभिषेकप्रियश्च फल्गुणस्य वरप्रदः उदच्छमितपापोगः फल्गुणेन प्रपूजितः बलिराजप्रियश्चैव फुल्लाम्बुजविलोचनः बलिप्रियो बलिर्बभ्रु ब्रह्मविष्मीशक्लेशकृते ब्रह्मविष्मीशरूपश्च ब्रह्मशक्रादिदुर्लभः पातदष्ट्या प्रमेयाङ्गो बिभ्रत्कवचकुण्डलः बहुश्रुतो बहुमतिर्ब्रह्मण्यो ब्राह्मणप्रियः बलप्रमथनो ब्रह्मा बहुरूपो बहुप्रदः बालार्कद्युतिमान् बालो बृहद्वक्षो बृहत्तमः ब्रह्माण्डभेदकृच्चैव भक्तसर्वार्थसाधकः भव्यो भोक्ता भीतिकृच्च भक्तानुग्रहकारकः भीतनोभैक्षकारी च भूसुरादिसुपूजितः भोगभाग्यप्रदश्चैव भस्मीकृतजगत्त्रयः भयानको भानुसूनुर्भूतिभूषितविग्रहः भास्वद्रतो भग्निमतां सुलभो मृकुटीमुखः भवभूतकटैस्तुत्यो भूतसङ्घसमावृतः राजष्णुर्भगवान् भीमो भक्ताभीष्टवरप्रदः भवभक्तैकचित्तश्च भक्तिगीतस्तवोन्मुखः भूतसन्तोषकारी च भक्तानां चित्तशोधकः भक्तिगम्यो भयहरो भावज्ञो भक्तसुप्रियः भूतितो भूतिकृद्भोज्यो भूतात्मा भुवनेश्वरः मन्दो मन्दगतिश्चैव मासमेव प्रपूजितः मुचुकुन्दसमाराध्यो मुचुकुन्दवरप्रदः मुचुकुन्दार्चितपदो महारूपो महायशाः महाभोगी महायोगी महाकायो महाप्रभुः महेशो महदैश्वर्यो मन्दारकुसुमप्रियः महाक्रतुर्महामानी महाधीरो महाजयः महावीरो महाशान्तो मण्डलस्थो महाद्युतिः महासुतो महोदारो महनीयो महोदयः मैथिलीवरदायी च मार्ताण्डस्य द्वितीयजः मैथिलीप्रार्थनाक्लिप्त दशकण्ठशिरोपहृत् मरामरहराराध्यो महेन्द्रादिसुरार्चितः महारथो महावेगो मणिरत्नविभूषितः
मेषनीचो महाघोरो महासौरिर्मनुप्रियः महादीर्घो महाग्रासो महदैश्वर्यदायकः महाशुष्को महारौद्रो मुक्तिमार्गप्रदर्शकः मकरकुम्भाधिपश्चैव मृगण्डुतनयार्चितः मन्त्राधिष्ठानरूपश्च मल्लिकाकुसुमप्रियः महामन्त्रस्वरूपश्च महायन्त्रस्थितस्तथा महाप्रकाशदिव्यात्मा महादेवप्रियस्तथा महाबलिसमाराध्यो महर्षिगणपूजितः मन्दचारी महामायी माषदानप्रियस्तथा माषोदनप्रीतचित्तो महाशक्तिर्महागुणः यशस्करो योगदाता यज्ञाङ्गोऽपियुगन्धरः योगी योग्यश्च याम्यश्च योगरूपी युगाधिपः यज्ञभृद्यजमानश्च योगो योगमिदाम्बरः यक्षराक्षसवेतालकूष्माण्डादिप्रपूजितः यमप्रत्यधिदेवश्च युगपद्मोगदायकः योगप्रियो योगयुक्तो यज्ञरूपो युगान्तकृत् रघुवंशसमाराध्यो रौद्रो रौद्राकृतिस्तथा रघुनन्दनसल्लापो रघुप्रोक्तजपप्रियः रौद्ररूपी रथारूढो राघवेष्टवरप्रदः रथी रौद्राधिकारी च राघवेन समर्चितः रोषात् सर्वस्वहारी च राघवेन सुपूजितः राशिद्वयाधिपश्चैव रघुभिः परिपूजितः राज्यभूपाकरश्चैव राजराजेन्द्रवन्दितः रत्नकेयूरभूषाढ्यो रमानन्दनवन्दितः रघुपौरुषसन्तुष्टो रघुस्तोत्रबहुप्रियः रघुवंशनृपैः पूज्यो रणन्मञ्जीरनूपुरः रविनन्दनराजेन्द्रो रघुवंशप्रियस्तथा लोहजप्रतिमादानप्रियो लावण्यविग्रहः लोकचूडामणिश्चैव लक्ष्मीवाणीस्तुतिप्रियः लोकरक्षो लोकशिक्षो लोकलोचनरञ्जितः लोकाध्यक्षो लोकवन्द्यो लक्ष्मणाग्रपूजितः वेदवेद्यो वज्रदेहो वज्राङ्कुशधरस्तथा विश्ववन्द्यो विरूपाक्ष विमलाङ्गविराजितः विश्वस्थो वायदारूढो विशेषसुखकारकः विश्वरूपी विश्वगोप्ता विभावसुसुतस्तथा विप्रप्रियो विप्ररूपो विप्राराधनतत्परः विशालनेत्रो विशिखो विप्रदानबहुप्रियः विश्वसृष्टिः समुद्भूतो वैश्वानरसमद्युतिः विष्णुर्विरिञ्चिर्विश्वेश विश्वकर्ता विशाम्पतिः विराडाधारचक्रस्थो विश्वभुक् विश्वभावनः विश्वव्यापारहेतुश्च वक्रक्रूरविवर्जितः विश्वोद्भवो विश्वकर्मा विश्वसृष्टिविनायकः विश्वमूलनिवासी च विश्वचित्रविधायकः विश्वधारविलासी च व्यासेन कृतपूजितः विभीषणेष्टवरदो वाञ्छितार्थप्रदायकः विभीषणसमाराध्यो विशेषसुखदायकः विषमव्ययाष्टजन्मस्थोऽप्येकादशफलप्रदः वासवात्मज सुप्रीतो वसुधो वासवार्चितः विश्वत्राणैकनिरतो वाङ्मनोतीतविग्रहः मिलान्मन्दिरमूलस्थो बलीमुखसुखप्रदः विपाशो विगदातङ्गो विकल्पपरिवर्जितः
वरिष्ठो वरदो वन्द्यो विचित्राङ्गो विलोचनः शुष्कोदरः शुष्कवपुः शान्तरूपी शनैश्चरः शूली शरण्यः शान्तश्च शिवायामप्रियङ्करः शिवभक्तिमतां श्रेष्ठः शूलपाणिः शुचिप्रियः श्रुतिस्मृतिपुराणज्ञः श्रुतिजालप्रबोधकः श्रुतिपारकसम्पूज्य श्रुतिश्रवणलोलुपः श्रुत्यन्तर्गतमर्मज्ञः श्रुत्येष्टवरदायकः श्रुतिलोपश्रुतिप्रीतः श्रुतीप्सितफलप्रदः शुचिश्रुतः शान्तमूर्तिः श्रुतिश्रवणकीर्तनः शमीमूलनिवासी च शमीकृतफलप्रदः शमीकृतमहाघोरः शरणागतवत्सलः शमीतरुस्वरूपश्च शिवमन्त्रज्ञमुक्तिदः शिवागमैकनिलयः शिवमन्त्रजपप्रियः शमीपत्रप्रियश्चैव शमीपर्णसमर्चितः शतोपनिषदस्तुत्यो शान्त्यादिगुणभूषितः शान्त्यादिषड्गुणोपेतः शङ्कवाद्यप्रियस्तथा श्यामरक्तसितज्योतिः शुद्धपञ्चाक्षरप्रियः श्रीहालास्य क्षेत्रवासी श्रीमान् शक्तिधरस्तथा षोडशद्वयसम्पूर्णलक्षणः षण्मुखप्रियः षड्गुणैश्वर्यसंयुक्तः षडङ्गावरणोज्ज्वलः षडक्षरस्वरूपश्च षक्षक्षोपरि संस्थितः षोडशी षोडशान्तश्च षक्षक्तिव्यक्तमूर्तिमान् षड्भावरहितश्चैव षडङ्गश्रुतिपारगः षट्कोणमध्यनिलयः षक्षात्रस्मृतिपारगः स्वर्णेन्द्रनीलमकुटः सर्वाभीर्तप्रदायकः सर्वात्मा सर्वदोषज्ञः सर्वगर्वप्रभञ्जनः समस्तलोकाभयदः सर्वदोषाङ्गनाशकः समस्तभक्तसुखदः सर्वदोषनिवर्तकः सर्वनाशक्षमः सौम्यः सर्वक्लेशनिवारकः सर्वात्मा सर्वदा तुष्टः सर्वपीडानिवारकः सर्वरूपी सर्वकर्मा सर्वज्ञः सर्वकारकः सुकृती सुलभश्चैव सर्वाभीर्तफलप्रदः सूर्यात्मजः सदा तुष्टः सूर्यवंशप्रदीपनः सप्तद्वीपाधिपश्चैव सुरासुरभयङ्करः सर्वसंक्षोभहारी च सर्वलोकहितङ्करः सर्वोदार्यस्वभावश्च सन्तोषात् सकलेष्टदः समस्तऋणिभिस्तुत्यः समस्तगणपावृतः समस्तगणसंसेव्यः सर्वानिष्टविनाशनः सर्वसौख्यप्रदाता च सर्वव्याकुलनाशनः सर्वसंक्षोभहारी च सर्वानिष्टफलप्रदः सर्वव्याधिप्रशमनः सर्वमृत्युनिवारकः सर्वानुकूलकारी च सौन्दर्यमृदुभाषितः सौराष्ट्रदेशोद्भवश्च स्वक्षेत्रेष्टवरप्रदः सोमयाजिसमाराध्यः सीताभीष्टवरप्रदः सुखासनोपविष्टश्च सद्यः पीडानिवारकः सौदामनीसन्निभश्च सर्वानुल्लङ्घ्यशासनः सूर्यमण्डलसञ्चारी संहारास्त्रनियोजितः सर्वलोकक्षयकरः सर्वानिष्टविधायकः सर्वव्याकुलकारी च सहस्रजपसुप्रियः सुखासनोपविष्टश्च संहारास्त्रप्रदर्शितः सर्वालङ्कारसंयुक्तकृष्णगोदानसुप्रियः सुप्रसन्नः सुरश्रेष्ठः सुघोषः सुखदः सुहृत् सिद्धार्थसिद्धसङ्कल्पः सर्वज्ञः सर्वदुःसुखी सुग्रीवसुहृदिः सारः सुकुमारः सुलोचनः
सुव्यक्तः सच्चिदानन्दः सुवीरः सुजनाश्रयः हरिश्चन्द्र समाराध्यो हेयो आदेयवर्जितः हरिश्चन्द्रेष्टवरदो हंसमन्त्रादिसंस्तुतः हंसवाह समाराध्यो हंसवाहवरप्रदः हृद्यो हृष्टो हरिसखो हंसो हंसगतिर्हविः हिरण्यवर्णो हितकृद्धर्षदो हेमभूषणः हविर्होता हंसगतिर्हंसमन्त्रादिसंस्तुतः हनुमदर्चितपदो हलधृक्पूजितः सदा क्षेमदः क्षेमकृत्क्षेम्यः क्षेत्रज्ञः क्षामवर्जितः क्षुद्रघ्नः शान्तिदः क्षेमः क्षितिभूषः क्षमाश्रयः क्षमादरः क्षयद्वारो नाम्नामष्टसहस्रकम् वाक्येनैकेन वक्ष्यामि वाञ्छितार्थं प्रयच्छति तस्मात् सर्वप्रयत्नेन नियमेन जपेत् सुधीः।